अथ श्री पितृ क्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ
क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्मजन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमाः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्मजन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमाः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्मजन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे
मोदन्तां च श्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमाः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्मजन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च श्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमाः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वदभ्यः कृतं पापं जन्मजन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्तां च श्वकान् गृहे पितृलोकगताः सर्वे मातामहपुरोगमाः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे
मोक्षलाभाय भूयसा। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वदभ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे। मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे। मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या। स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो। मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वदभ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे। मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे। मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या। स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो। मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वदभ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा। मातृपितृपुरोगमः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे। मोदन्तां च स्वकान् गृहे पितृलोकगताः सर्वे। मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यदन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्यं विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पितृ क्षन्तव्या ह्यपराधिनः।
पितरः सर्वदेवेशाः कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा।